श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीपूर्णबोधगुरुतीर्थपयोद्धिपारा कामारिमक्षविषमक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्स्वहंसा देवालिसेवितपरङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सुसत्त्वा नीचोच्चभावमुखनक्रगणैः समेता दुर्वाद्यजापतिगणैर्गुरुराघवेन्द्र वाग्देवता सरिदमम् विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वयभक्तिमध्या अगाद्रसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु माम् सदायम् श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्धसमस्तसम्पते देवस्वभावो दिवजद्रुमोऽयम् इष्टप्रदो मे सततम् स भूयात् भव्यस्वरूपो भवदुःखतोला सङ्घाग्निचर्यस्वकथैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवध्यवेशः प्रत्यर्प्यमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्ति विज्ञानवाग्देहसुपातवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयत्सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत् प्रख्यातपुण्यावहः दुस्तापत्रयनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदो ग्रामः पापापहस्तम् प्रये यत्पादकञ्जरजसा परिभूषिताङ्गाः यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचः तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्था सुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो इति राट् गुरुर्मेत्याभयापहः ज्ञानभक्तिसुपुत्रायुः यशस्श्रीपुण्यवर्धनः प्रतिवादिजयस्वान्ता भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रः न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रः न विद्यते दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः शापानुग्रहचक्रोऽन्यो राघवेन्द्रः न विद्यते अज्ञानविस्मृतिभ्रान्ति संशयापस्मृतिक्षयाः चन्द्राकम्पवचक्रौण्य मुखायेचेन्द्रियोद्भवाः दोषाश्चेनाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान् नित्यम् इष्टार्थास्युः न संशयः हन्तुनः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मविते इति कालत्रये नित्यम् प्रार्थनाम् यः करोति सः यः मुत्राप्त सर्वेषु मोदते नात्र संशयः अगम्य महिमा लोके राघवेन्द्रो महायशाः श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवतु सुधानगः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतम् जनम् शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेद शास्त्रार्थज्ञानसिद्धये संसारे सागरे
प्रकृतितो गाढे सदा दुस्तरे सर्वावद्यजलग्रहेरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे अमितभयस्तोमादिप्रेमोत्कटे दुःखोत्पृष्टविशेषमुद्धर गुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिः स्यात् एढमूकोऽपि वाक्पतिः पूर्णायोः पूर्णसम्पत्तिः स्तोत्रस्यास्तजपात् भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्य पङ्गुःखञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतिः सजङ्गालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योनोत्तममिदम् स्तोत्रम् अष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादि पीडा तस्य न जायते एतत्स्तोत्रम् समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्य ज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यात् नात्र कार्याविचारणा राजचोरमहाव्याघ्र सर्पनक्रादिपीडनम् न जायते स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्वरण्यः पठेत् स्तोत्रम् दिव्यमिदम् सदा हि भवेत् तस्याः सुखम् किञ्चना किञ्चिष्टात्मसमृद्धिरेव कमला नाथप्रसादोदयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयाश्रोत्रिः इति श्रीराघवेन्द्राय गुरुराजप्रसादः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्यप्पणाभिः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताम् कल्पवृक्षाय नमताम् कामधेनवे।